इकारान्तः पुल्लिङ्गः हरि शब्दः। इकारान्तः पुल्लिङ्गः हरि शब्दः। हरिः हरिः हरी हरी हरयः हरयः। हे हरे हे हरे हे हरी हे हरि हे हरयः हे हरयः। हरिं हरिं हरी हरि हरीन् हरीन् हरिणा हरिणा हरिभ्यां हरिभ्यां हरिभिः हरिभिः हरये हरये हरिभ्यां हरिभ्यां हरिभ्यः हरिभ्यः हरेः हरेः हरिभ्यां हरिभ्यां हरिभ्यः हरिभ्यः हरेः हरेः हर्योः हर्योः हरीणां हरीणां हरौ हरौ हर्योः हर्योः हरिषु हरिषु हरिः हरी हरयः हरिः हरि हरयः हरिः हरि हरयः। हे हरे हे हरी हे हरयः हे हरे हे हरि हे हरयः हे हरे हे हरि हे हरयः। हरिं हरी हरीन् हरिं हरि हरीन् हरिं हरि हरीन् हरिणा हरिभ्यां हरिभिः हरिणा हरिभ्यां हरिभिः हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरये हरिभ्यां हरिभ्यः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हर्योः हरीणां हरेः हर्योः हरीणां हरेः हर्योः हरीणां हरौ हर्योः हरिषु हरौ हर्योः हरिषु हरौ हर्योः हरिषु हरिः हरी हरयः हे हरे हे हरी हे हरयः हरिः हरि हरयः हे हरे हे हरि हे हरयः हरिः हरि हरयः हे हरे हे हरि हे हरयः हरिं हरी हरीन् हरिणा हरिभ्यां हरिभिः हरिं हरि हरीन् हरिणा हरिभ्यां हरिभिः हरिं हरि हरीन् हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हर्योः हरीणां हरौ हर्योः हरिषु हरेः हर्योः हरीणां हरौ हर्योः हरिषु हरेः हर्योः हरीणां हरौ हर्योः हरिषु हरिः हरी हरयः हे हरे हे हरी हे हरयः हरिं हरी हरीन् हरिः हरि हरयः हे हरे हे हरि हे हरयः हरिं हरि हरीन् हरिः हरि हरयः हे हरे हे हरि हे हरयः हरिं हरि हरीन् हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः
हरिभ्यां हरिभ्यः हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हर्योः हरीणां हरौ हर्योः हरिषु हरेः हर्योः हरीणां हरौ हर्योः हरिषु हरेः हर्योः हरीणां हरौ हर्योः हरिषु इकारान्तः पुल्लिङ्गः हरिशब्दः हरिः हरी हरयः हे हरे हे हरि हे हरयः हरिं हरि हरीं हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हर्योः हरीणां हरौ हर्योः हरिषु